ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 20 श्लोका 5। इन्द्रः त्वत् उत्कर्षकृतात्। इन्द्रः त्वत् उत्कर्षकृतात् अमर्षात् अमर्षात्। इन्द्रस्त्वदुत्कर्षकृतादमर्षात् इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षन अस्मिन् ववर्षन अस्मिन् ववर्षनास्मिन् ववर्षनास्मिन् अजनाभवर्षे अजनाभवर्षे ववर्षनास्मिन्नजनाभवर्षे ववर्षनास्मिन्नजनाभवर्षे इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्नजनाभवर्षे इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्नजनाभवर्षे। यदा तदा त्वं निजयोगशक्त्या निजयोगशक्त्या यदा तदा त्वं निजयोगशक्त्या यदा तदा त्वं निजयोगशक्त्या स्ववर्षम् एनत् स्ववर्षम् एनत् स्ववर्षमेनत् स्ववर्षमेनत् व्यदधाः सुवर्षं व्यदधाः सुवर्षं व्यदधाः सुवर्षं व्यदधाः सुवर्षं स्ववर्षमेनत् व्यदधाः सुवर्षं स्ववर्षमेनत् व्यदधाः सुवर्षम्। यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेनत् व्यदधाः सुवर्षं यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेनत् व्यदधाः सुवर्षम्। इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्नजनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेनत् व्यदधाः सुवर्षम्। इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्नजनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेनत् व्यदधाः सुवर्षम्। इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्नजनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेनत् व्यदधाः सुवर्षम्। इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्नजनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेनत् व्यदधाः सुवर्षम्।